सर्वदेवकृत लक्ष्मीस्तोत्रम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्ध सत्त्वस्वरूपे च कपादि परिवर्जित्ये उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत् सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रस्येश्वर्यधिदेवी त्वं त्वत्कलाः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीः देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रस्येश्वरी त्वं च वृन्दावने वने कृष्णप्रिया त्वं भण्डिरे चन्द्राचन्दनकानने विरजा चम्पकवने शतं शृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बकानने अपि च राजलक्ष्मी राजगेहे गृहलक्ष्मी गृहे गृहे इत्युक्त्वा देवता सर्वाः मुनौ योमनवस्तथा रुरुदुर्नर्मवदनाः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरी रम्या मतिसुप्रियवादिनीं पुत्रो पौत्रवतीं शुद्धां कुलजं कोमलाम्बराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्यं युक्तं च विद्यावन्तं यशस्विनं भ्रष्टो राज्ये लभेत् राज्यं भ्रष्टो श्रीर्लभेत् श्रियं हतबन्धुर्लभेत् बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वतधर्ममक्षयः सुहृत्पदम् इति सर्वदेवकृत लक्ष्मीस्तोत्रं सम्पूर्णम्।